ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वनावेव सिन्धुं दुरिताचाग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचिनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्मे सुतरसितरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूष्यपूर्वी बहुला न ऊर्वी भवां तूकाय तनयाय शम्यो विश्वानि नो दुर्गः जातवेदा सिन्धुं नानावदुरितातिपर्षीम् अग्ने अत्रिवन्मनसा गृहणोऽस्मा